गणनात्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम् ॐ महागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती श्रीनामवित्रियवतु। ॐ सरस्वत्यै नमः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ जातवेदसे सुनवामसो ममनाति यतो नितः तिवेदः सनः परिषदति पुत्राणि विश्वानादेव सिन्धुः सुविताज्ञप्तिः कामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु तुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् भस्मभिरपि दुर्गाणि विश्वाः पूश्च पृथ्वी बहुलान भुवि भवातो आयतनयाय सेयोः विश्वाहिनो दुर्गः जातवेद सिन्धुर्ननावातु ददातु परिषि अग्ने अत्रिवन्मनसा गुणानो स्वाकं वोच्चविता तरुणाः वदनाजितकं सहमानमुग्रमग्निपुं हुरेम परम सधस्तात् सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुर्गाग्निः प्रक्रोशिकमीढ्यो अध्वरेषु सनाकः होतानव्यस्य सस्ति स्वाञ्चागे तर्वं क्षिप्रय स्वाच्छभ्यं च सौभगमायतस्व गोभिच्चुष्टमयिजो निषिक्तं तवेन्द्र विष्णो